सर्वावस्थाङ्गतोऽपि वा यस्मरे पुण्डरीकाक्षं सभयाभ्यन्तरशुचिः आवाहनं नारायणं पद्मपवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं सुगं गौडपदं महान्तं गोविन्दयोगेन्द्रमतास्य शिष्यं श्रीशङ्कराचार्यमतास्य पद्म पादं च हस्तामलकं च शिष्यं तं त्रोटकं वातिहकारमन्यान् अस्मद्गुरुन् सन्ततमानतोऽस्मि श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः यद्वारे निखिलान्निलिम्पपरिषत् सिद्धिं विदत्ते निशं श्रीमत्श्रीलसितं जगद्गुरुपदं नत्वात्मधृतिं कथा लोकाज्ञानपयोदपाडनधुरं श्रीशङ्करं शर्मदं ब्रह्मानन्दसरस्वतीं गुरुवरं ध्यायामि ज्योतिर्मयम् आवाहनं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। आसनं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। स्नानं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। वस्त्रं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। चन्दनं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। अक्षतं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। पुष्पं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। धूपं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। दीपं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। नैवेद्यं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। ताम्बूलं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। श्रीफलं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। आरातिकं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरातिकं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः। पुष्पाञ्जलिं गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परं ब्रह्म व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। श्रीब्रह्मानन्दतिं विश्वातीतं गगनसदृशं तत्त्वमक्षादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदेशाक्षिभूतं भावातीतं त्रिगुणसहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणं कमलेभ्यो नमः।